హాయ్ అండి అందరికీ నేను కిరణ్మై మనం ఈ వీడియోలో కనకధార స్తోత్రాన్ని తెలుసుకుందాం తరువాత వీడియోలో కనకధార స్తోత్ర అర్థాన్ని కూడా తెలుసుకుందాం వీడియోలని మధ్యలోనే స్కిప్ చేయకుండా చివరి వరకు చూడటానికి ప్రయత్నించండి నచ్చినట్లయితే లైక్ చేసి నలుగురికి షేర్ చేయండి మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ సంబన్ని ప్రెస్ చేయండి మరిన్ని వీడియోలు మీకు ముందుగా చూడతాయి ఇప్పుడు వీడియోలోకి వెళ్దాం వందే వందారు వంద కందలం బంధురం ఆమందానందోహ బంధురేలూషణమాశ్రయంతి భృంగాంగళం అంగీకృతఖిల విభూతిరపాంగలీల माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहिर्विदधती वदने मुरारेः प्रेमत्रपा प्रणहितानि गदागतानि मालादृशोन्मथुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षनाथम् इन्दीवरोदरसहोदरमिन्दिरायाः आकेकरस्थितकनिकपक्ष्मनेत्रं भूत्यैभवेन्मम भुजङ्गश्रियाङ्गनायाः कालाम्बुदालिलितोरसि कैटभारेः धाराधरे स्फुरति यातटिदङ्गने वा मातुः समस्त जगतां भद्राणि मे दिसतु भागवनन्दनायाः बाह्वन्तरे मुरजित्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रेदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गलीयभाजिमधुमाथिनिमन्मथेन मय्या पतेत्तदिह मन्थरमीक्षणार्थं मन्दालसञ्जमकरालय कन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा अस्मिन् किञ्चन विहङ्गसि संविशन्ने दद्यादयानुपवनो द्रविनाम्बुधारा अस्मिन् किञ्चन विहङ्गसि संविशन्ने दुष्कर्मघर्ममपनीयचिराय दूरम् नारायणप्रणयनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि ययादयाद्रा याद दृष्टा श्रीविष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीदेवतेति गरुडध्वजसुन्दरीति शेकम्भरीति शशिशेखरवल्लभेति सृष्टिस्तिथिप्रलयकेलिशुसंस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु सुखकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणान्नवायै सिक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिभननायै नमोस्तु ना दुग्धोद्धतिजन्मभूम्यै नमोस्तु सोमामृतसोदराय नमोऽस्तु नारायणवल्लभायै ना नमोऽस्तु हे नमस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापराय नमोस्तु शायुधवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु कान्त्यै कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरचितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिसं कलयन्तु नान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारि रुदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतरां सुखगन्धमार्यशोभे भगवति हरिवल्लभे मनोग्ने त्रिभुवनभूतिकरि प्रसीद मह्यं भगवति हरिवल्लभे मनोग्ने त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारु जलप्लुताङ्गीम् प्रातर्नमामि जगतां जननी गृहिणी अमृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितै रपाङ्गैः अवलोकय माम् अकिञ्चणानाम् प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवीमध्य लसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मी कमलासनपाणिनाललाटे लिखितामक्षरपङ्क्तिम् अस्य जन्तोः परिमाचय मातरङ्गिनाथे धनिकद्वारनिवासदुःखदोग्ध्रीम् अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय कल्पयपद्मवासे लीलागृहं मे हृदयारविन्दं तु वन्ति ये स्तुतिभिरमुभिरन्वहं त्रिभुवनमातरं रमा गुणाधिकां गुरुतरभाग्यभाजिना भवन्ति ते भुवि भुदभावितासयाः सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पटे नित्यं सकुबेरसमो भवेत् इति श्रीमच्छङ्करभगवद्गुतं कनकधारास्तोत्रं सम्पूर्णम्